सर्वतादिसर्वेभ्यो नमस्ते अस्तरुद्ररूपे नमो अस्तपृथिव्यम्बं अहय्यगृङ्गं प्रत्यक्षं ह्रीपटस्वाहा शिवाय नमः सर्वने मम मातस्य गुरुस्वाहा मम अघोरमन्त्र एव कार्यसिद्धिः ओम अघोरेभ्यो घोरघोरतरेभ्यो सर्वतादिसर्वेभ्यो नमस्ते हस्तरुद्ररूपे नमो अस्तपृथिव्यम्बं अहय्यगृङ्गं प्रत्यक्षं ह्रीपटस्वाहा शिवाय नमः सर्वने मम मातस्य गुरुस्वाहा मम अघोरमन्त्र एव कार्यसिद्धिः ओम अघोरेभ्यो घोरघोरतरेभ्यो सर्वतादिसर्वेभ्यो नमस्ते अस्तरुद्ररूपे नमो अस्तपृथिव्यम्बं अहय्यगृङ्गं प्रत्यक्षं ह्रीपटस्वाहा शिवाय नमः सर्वने मम मातस्य गुरुस्वाहा मम अघोरमन्त्र एव कार्यसिद्धिः ओम अघोरेभ्यो घोरघोरतरेभ्यो सर्वतादिसर्वेभ्यो नमस्ते अस्तरुद्ररूपे नमो अस्तपृथिव्यम्बं अहय्यगृङ्गं प्रत्यक्षं ह्रीपटस्वाहा शिवाय नमः सर्वने मम मातस्य गुरुस्वाहा मम अघोरमन्त्र एव कार्यसिद्धिः ओम अघोरेभ्यो घोरघोरतरेभ्यो सर्वतादिसर्वेभ्यो नमस्ते अस्तरुद्ररूपे नमो अस्तपृथिव्यम्बं अहय्यगृङ्गं प्रत्यक्षं ह्रीपटस्वाहा शिवाय नमः सर्वणे मम मातस्य गुरुस्वाहा मम अघोरमन्त्र एव कार्यसिद्धिः ओम अघोरेभ्यो घोरघोरतरेभ्यो सर्वतादिसर्वेभ्यो नमस्ते अस्तरुद्ररूपे नमो अस्तपृथिव्यम्बं अहय्यगृङ्गं प्रत्यक्षं ह्रीपटस्वाहा शिवाय नमः सर्वणे मम मातस्य गुरुस्वाहा मम अघोरमन्त्र एव कार्यसिद्धिः ओम अघोरेभ्यो घोरघोरतरेभ्यो सर्वतादिसर्वेभ्यो नमस्ते अस्तरुद्ररूपे नमो अस्तपृथिव्यम्बं अहय्यगृङ्गं प्रत्यक्षं ह्रीपटस्वाहा शिवाय नमः सर्वने मम मातस्य गुरुस्वाहा मम अघोरमन्त्र एव कार्यसिद्धिः ओम अघोरेभ्यो घोरघोरतरेभ्यो सर्वतादिसर्वेभ्यो नमस्ते अस्तरुद्ररूपे नमो अस्तपृथिव्यम्बं अहय्यगृङ्गं प्रत्यक्षं ह्रीपटस्वाहा शिवाय नमः सर्वणे मम मातस्य गुरुस्वाहा मम अघोरमन्त्र एव कार्यसिद्धिः ओम अघोरेभ्यो घोरघोरतरेभ्यो सर्वतादिसर्वेभ्यो नमस्ते अस्तरुद्ररूपे नमो अस्तपृथिव्यम्बं अहय्यगृङ्गं प्रत्यक्षं ह्रीपटस्वाहा शिवाय नमः सर्वणे मम मातस्य गुरुस्वाहा मम अघोरमन्त्र एव कार्यसिद्धिः ओम अघोरेभ्यो घोरघोरतरेभ्यो सर्वतादिसर्वेभ्यो नमस्ते अस्तरुद्ररूपे नमो अस्तपृथिव्यम्बं अहय्यगृङ्गं प्रत्यक्षं ह्रीपटस्वाहा शिवाय नमः सर्वणे मम मातस्य गुरुस्वाहा मम अघोरमन्त्र एव कार्यसिद्धिः ओम अघोरेभ्यो घोरघोरतरेभ्यो सर्वतादिसर्वेभ्यो नमस्ते अस्तरुद्ररूपे नमो अस्तपृथिव्यम्बं अहय्यगृङ्गं प्रत्यक्षं ह्रीपटस्वाहा शिवाय नमः सर्वणे मम मातस्य गुरुस्वाहा मम अघोरमन्त्र एव कार्यसिद्धिः ओम अघोरेभ्यो घोरघोरतरेभ्यो सर्वतादिसर्वेभ्यो नमस्ते अस्तरुद्ररूपे नमो अस्तपृथिव्यम्बं अहय्यगृङ्गं प्रत्यक्षं ह्रीपटस्वाहा शिवाय नमः सर्वणे मम मातस्य गुरुस्वाहा मम अघोरमन्त्र एव कार्यसिद्धिः ओम अघोरेभ्यो घोरघोरतरेभ्यो सर्वतादिसर्वेभ्यो नमस्ते अस्तरुद्ररूपे नमो अस्तपृथिव्यम्बं अहय्यगृङ्गं प्रत्यक्षं ह्रीपटस्वाहा शिवाय नमः सर्वणे मम मातस्य गुरुस्वाहा मम अघोरमन्त्र एव कार्यसिद्धिः ओम अघोरेभ्यो घोरघोरतरेभ्यो सर्वतादिसर्वेभ्यो नमस्ते अस्तरुद्ररूपे नमो अस्तपृथिव्यम्बं अहय्यगृङ्गं प्रत्यक्षं ह्रीपटस्वाहा शिवाय नमः सर्वणे मम मातस्य गुरुस्वाहा मम अघोरमन्त्र एव कार्यसिद्धिः ओम अघोरेभ्यो घोरघोरतरेभ्यो
सर्वतादिसर्वेभ्यो नमस्ते अस्तरुद्ररूपे नमो अस्तप्रचिद्विबम्बम् अहय्यग्रङ्गं प्रत्यक्षं ह्रे ह्रे पट स्वाहा शिवाय नमः सर्वणे मम मातस्य गुरुस्वाहा मम अघोरमन्त्र एव कार्यसिद्धिः ओम अघोरेभ्यो घोरघोरतरेभ्यो सर्वतादिसर्वेभ्यो नमस्ते अस्तरुद्ररूपे नमो अस्तप्रचिद्विबम्बम् अहय्यग्रङ्गं प्रत्यक्षं ह्री ह्री पट स्वाहा शिवाय नमः सर्वने मम मातस्य गुरुस्वाहा मम अघोरमन्त्र एव कार्यसिद्धिः ओम अघोरेभ्यो घोर